श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं पञ्चविंशत्यधिकशततमः सर्गः। अयोध्यां तु समालोक्य चिन्तयामास राघवः, प्रियकामः प्रियं रामस्ततस्त्वरितविक्रमः। चिन्तयित्वा ततो दृष्टिं वानरेषु न्यपातयत्, उवाच धीमान् तेजस्वी हनुमन्तं प्लवङ्गमम्। अयोध्यां त्वरितो गत्वा शीघ्रं प्लवग सत्तम, जानीहि कच्चित् कुशली जनो नृपति मन्दिरे। शृङ्गवेरपुरं प्राप्य गुहं गहन गोचरं, निषादतिपतिं ब्रूहि कुशलं वचनान् मम। श्रुत्वा तु मां कुशली कुशलिनं कुशलिनं रोगम् अरोगं विगतज्वरं, भविष्यति गुहः प्रीतः सममात्म सब सखा। अयोध्यायाश्रते मार्गं प्रवृत्तिं भरतस्य च, निवेदयिष्यति प्रीतो निषाधातिपतिर्गुहः। भरतस्तु त्वया वाच्यः कुशलं वचनान् मम। सिद्धार्थं शंस मां तस्मै सभार्यं सह लक्ष्मणं, हरणं चापि वैदेह्या रावणेन बलीयसा। सुग्रीवेण च संवादं वालिनश्चवदं रणे। मैथिल्यन्वेषणं चैव यथा चाधिगता त्वया। मैथिल्यन्वेषणं चैव यथा चाधिगता त्वया। लङ्घयित्वा महातोयम् आपगात् पतिमव्ययम् उपयानम्, समुद्रस्य सागरस्य च दर्शनं। यथा चकारितस्येतु रावणस्य रावणश्च यथा हतः। वरदानं महेन्द्रेण ब्रह्मणा वरुणेन च, महादेवप्रसादाच्च पित्रा मम समागमम्। उपयातं च मां सौम्य भरताय निवेदय, सह राक्षसराजेन हरिणामीश्वरेण च। जित्वा शत्रुगणान् राम प्राप्य चानुत्तमं पप्यशः। उपायाति समृद्धार्थः सह मित्रैर्महाबलैः, एतत् श्रुत्वा यमाकारं भजते भरतस्ततः। स च ते वेदितव्यः स्यात् सर्वं यच्छापि मां प्रति, ज्ञेया सर्वे च वृत्तान्ता भरतस्येऽङ्गितानि च। तत्त्वेन मुखवर्णेन दृष्ट्या व्याभाषितेन च, सर्वकामसमृद्धं हि हस्त्यक्षरभसङ्कुलं। पितृस्पैतामहं राज्यं कस्य नावर्तयेन्मनः। सङ्गत्या भरतः श्रीमान् राज्येनार्तिं स्वयं भवेत्। प्रशास्तु वसुधां सर्वाम् अखिलां रघुनन्दनः, तस्य बुद्धिं च विज्ञाय व्यवसायं च वानर। यावन्न दूरं यातास्म क्षिप्रमागन्तुमर्हसि इति प्रतिसमादिष्टो हनुमान् मारुतात्मजः। मानुषं धारयन् रूपम् अयोध्यां त्वरितो ययौ, अतोत्पपात वेगेन हनुमान् मारुतात्मजः। गरुत्वानिव वेगेन जिगृक्षन् अनुरगोतमम्, लङ्घयित्वा पितृपथं विहगेन्द्रालयं शुभं। गङ्गा यमुनयोर्भीमं समतीत्य समागतम्। शृङ्गवेरपुरं प्राप्य गृहमासाद्य वीर्यवान्, स वाचा शुभया हृष्टो हनुमानिदमब्रवीत्। सखा तु तव काकुस्थो रामः सत्यपराक्रमः, ससीतः सह सौमित्रिः सत्वां कुशलमब्रवीत्। पञ्चमी मध्य रजनी मुषित्वा वचनान् मुनेः, भरद्वाजाभ्यनिज्ञातं द्रक्ष्यस्यत्रैव राघवन्
राघवं राघवत् एवम् उक्त्वा मातेज सम्प्रहृष्ट तनूरुहः उत्पपातमावेगात् वेगवान् अविचारयन् सोपश्यत् रामतीर्थं च नदीं वालुकिनीं च नदीं वालुकिनीं तथा वरूतिं गोमतीं चैव भीमं शालवलं वनं तथा प्रजाश बहुसाहस्री स्फीताञ्जनपदानपि स गत्वा दूरमध्वानं त्वरितः कपिकुञ्जरः आससाद द्रुमान् फुल्लान् नन्दिग्रामम् अमीपगान् सुराधिपस्योपवने यथा चैत्ररथे द्रुमान् स्त्रीभिः समुत्रैः पौत्रैश्च रममाणैः स्वलङ्कृतैः क्रोशमात्रे त्वयोध्याया क्षीरकृष्ण जिनाम्बरम् ददर्श भरतं दीनं कृशमाश्रम वासिनं जटिलं मलदिग्धाङ्गं भ्रातृव्यसनकर्षितं फलमूलाशिनं धान्यं तापसं धर्मचारिणं समुन्नत जटाभारं वल्कलाजिनवाससं नियतं भावितात्मानं ब्रह्मर्षि समतेजसं पादुके ते पुनस्कृत्य प्रशासन्तं वसुन्धरां चातुर्वर्ण्यस्य लोकस्य त्रातारं सर्वतो भयात् उपस्थितममात्यैष शुचिभिश्च पुरोहितैः बलमुख्यैश्च युक्तैश्च काषायाम्बरधारिभिः नहि ते राजपुत्रं तं चीरकृष्णाजिनाम्बरम् परिभोक्तुं व्यवस्यन्ति पौरा वै धर्मवत्सलौ वत्सला तं धर्ममिव धर्मज्ञं देहबन्धमिवापरम् उवाच प्राञ्जलिर्वाक्यं हनुमान् मारुतात्मजः वसन्तं दण्डकारण्ये यं त्वं विचीरजटाधरम् अनुशोचसि काकुत्स्थं त्वां कौशलमब्रवीत् प्रियमाख्यामि ते देव शोकं त्यज सुदारुणम् अस्मिन् मुहूर्ते भ्रात्रा त्वं रामेण सह सङ्गतः निहत्य रावणं रामः प्रतिलभ्य च मैथिलीम् उपयाति समृद्धार्थः सह मित्रैर्महाबलैः लक्ष्मणश्च महातेजा वैदेही च यशस्विनी सीता समग्रा रामेण महेन्द्रेण शची एवमुक्तो हनुमता भरतः कैकयी सुतः पपात सहसा हृष्टो हर्षान्मोघमुपागमत् ततो मुहूर्तादुत्थाय प्रत्याश्वस्य च राघवः हनुमन्तमुवाचेदं भरतः प्रियवादिनम् अशोकजै प्रीतिमयैः कपिमालिङ्ग्य सम्भ्रमात् शिशे च भरतः श्रीमान् विपुलैरश्रुभि अश्रुबिन्दुभिः देवो मानुषो वा देवो वा मानुषो वा त्वमनुक्रोशदिहागतः प्रियाख्यानस्य ते सौम्ये सौम्य ददामि ब्रुवतः प्रियम् गवां शतसहस्रं च ग्रामाणां च शतं प्रतं शतं परं सकुण्डला शुभाचाराः भार्याः कन्यास्तु षोडश हेमवर्णाः सुना सोरुः शशिसौम्यानना स्त्रियः सर्वाभरणसम्पन्नाः सम्पन्ना कुलजा जातिभिः निशम्य रामागमनं नृपात्मजः कपिप्रवीरस्य तदाद्भुतोत्पमं प्रहर्षितो रामदिदृक्षया भवत् पुनश्च हर्षादिदम् अब्रवीत्वचः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे पञ्चविंशत्यधिकशततमः सर्गः।